ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्म विद्वरं सद्गुरुं ब्रह्म विद्मरम्। ओम श्रीमन्नारायणीयम् अथ ध्यानम्। ओम श्री गणेशाय नमः। ओम श्री गुरुभ्यो नमः। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमा कोमलहस्ताब्ज सम्भावितललाटकम् हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्सजं वेट्रिवेल् मुरुगनुक्कु हरो हर हरा। भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामिये शरणमय्यप्पा कोमलं कूजनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। सायंकाले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणां सुरवरगणिका मोहनापाङ्गमूर्तिम् सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्या सहस्रैः वन्देऽहं रासकेलीरतमति सुभगं पश्य गोपालकृष्णम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्दं कौस्तुभश्री परिगतवनमालोहाराभिरामम्। श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। मोक्षाब्धिसारमय भागवताख्य दध्नो नारायणीय नवनीत महो गृहीत्वा मायामयौघ परितप्त जनाय योगात् नारायणावनिसुराय नमोऽस्तु तस्मै। गंगा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं स्वा सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाभियत्नान्यपि कलिसमये त्वत्प्रसादात्मय प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिमध्यतु ऋषयः तेषु मा सज्जयेथाः। हरये नमः। गोपिका जीवन स्मरण गोविंदा गोविंदा। श्री पोन्नु गुरुवायूरप्पने शरणं आनंद चिन्मयने शरणं चोटानिक्कर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन् नमस्ते।
इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजस्त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तिं दत्त्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपोऽयं वशाभिः सर्वान् जन्तून्नत्यवर्तिष्ठ्य शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेन दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तसरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनां पाददेशे श्यान्त्यर्थी श्रान्तिदोषि स्वकानां त्वत्सेवायां वैभवात् दुर्निरोधं युध्यन्तन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पतैक्राग्यसिद्ध्यै नक्राकान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिर्व्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्राह्मेशाध्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् सदा सर्वत्र नाम गोविन्द संकीर्तनं गोविन्द गोविन्द हस्तीन्द्रत्वं हस्तपद्मेन धृत्वा चक्रेण त्वं नखवर्यं व्यदारिः गन्धर्वेऽस्मिन् मुक्तशापे स हस्ती त्वत्सारूप्यं प्राप्य दीदीप्यते स्म एतद्वृत्यं त्वाञ्चमाच प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं तिष्ण्यं विष्णुं पाहि वातालयेश नारायणो अखिलगुरो भगवन्नमस्ते दुर्वासासुरवनिताप्त दिव्यमाल्यम् शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानां शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरचितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्य स्तुतमहिमा चिरन्तदानीं प्रादुषन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय धृतमथ वासुकिं वरत्रां पाथोद्धौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैर्व्याजात् त्वं भुजगमुखे करोऽसुरारीम् शुद्धाद्रौ शुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठां सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द वज्रात् स्थिरतरकर्पणेन विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधिः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्नदीवृधस्तान् उद्दामभ्रमणजवो नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् आभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ता नुनुरुपात्तपुष्पवर्षाः
दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देव वारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुमितिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः संराजन् पवनपुरेश पाहि रोगात् नारायण अखिलगुरो भगवन् नमस्ते। गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् ॐ श्रीनीलकण्ठाय नमः। विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषि शून्यधास्त्रिधामन् हयरत्नमभूदथेबरत्नम् जुतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परापत्तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः। ॐ श्रीमहालक्ष्म्यै नमः। त्वयि तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयिस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेक जलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वर्णस्रजमात्तभृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षण श्रीपरिवृश्य परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदस्त्वमेनामतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्त्युहर मारुतालयेश। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। सदा सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद। नारायण अखिल गुरो भगवन् नमस्ते। उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्थिरो दधितदेव भवत्प्रभावात् उद्यत्स्वयूथ्य कलहादितिजा बभूवुः श्यामांरुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढराग विवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पंक्तिप्रभेद विनिवेशित देव दैत्या लीला विलास गतिभिः समदाः सुधान्ताम् अस्मास्वियं प्रणयिरीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्ध परिपीत सुधं व्यलावीः त्वत्तः सुधाहरण योग्य फलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्छकिरणे बलिदैत्य माया व्यामोहिते सुरगणे त्वमिहा विरासीः
त्वङ्कालनेमि मालिमुखाञ्जघण्ठ शक्रो जघान बलिजम्भवलान् सपाकान् शुष्कार्धदुष्करवधेन मुचौ च लूने फेनेन नारदगिरान्यरुणोरणन् त्वम् योषावपुर्दनुज मोहन माहितन्ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोतिरोधाः आरामसीमणि च कन्दुकघातलीलालोलायमान नयनाङ्कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनो भूवेगातनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्ष विकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमवपात निकेतनाथ स्वामिये शरणमय्यप्प स्वामिये शरणमय्यप्प स्वामिये शरणमय्यप्प नारायण अखिल गुरो भगवन् नमस्ते। शक्रेण संयन्ति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनु क्रतुवर्धितोष्मा विक्रान्तिमान भयनिलीन सुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशादतिर्विषण्णा तं काश्यपन् निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशामचर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासिः नम्रान् च तामीह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासिः त्वं काश्यपे तपसि सन्निधत्तादानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्य रूपं सा द्वादशी श्रवण पुण्यदिने भवन्तम्। ओम श्री महाविष्णवे नमः। पुण्याश्रमन्तमभिर्वर्षति पुष्पवर्षैर्हर्षाकुले सुरगणे कृततूर्यघोषे भद्वाञ्जलिं जय जयेति नुत पितृभ्यां त्वन्ततक्षणे पटुतमौ वटुरूपमाधाः। बोलो श्री वामन देव महाराज की जय। तावत् प्रजापति मुखैरूपनीय मौञ्जी दण्डाजिनाक्षवलयादिभिरर्चयमानः देदीप्यमान वपुरीश कृतग्निकार्यस्त्वन्प्रास्थिता बलिगृहं प्राकृताश्वमेधम् गात्रेण भावि महिमा मोचित गौरवं प्रागव्यावृणवतेव धरणीं चलयन्न यासिः छत्रं परोष्मतिरनार्थमिवाददानोः दानः दण्डं च दानवजनेष्विव सन्निधातुं तानर्मदोत्तरतटे हयमेधशालाम् आसे दुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगी नु कोऽयमिति शुक्रमुखैश्च शङ्के आनीतमाशु भृगुभिर्महसाभिभूतैस्त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृति परिनिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतो नुतदिदन्दिति जोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं स त्वां विभो गुरुपुरालय पालयेथा। नारायणाखिल गुरु भगवन् नमस्ते। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि
त्वामाराध्यन्नजितरजयन्नञ्जलिः सञ्जगात मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनी वापि सर्वं प्रदास्ये तामाक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु गतिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां स दृप्यन् यस्माद्दर्पातृपदपरिपूर्त्य क्षमः शेपवादान् बन्धञ्चासावगमददर्होऽपि गाढोपशान्त्यैः पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्कीदित्युक्तेऽस्मिन् वरद भवते तातु कामे ततोऽयं दैत्याचार्यस्तव खलु परीक्षार्थनः प्रेरणार्थं मामादेव देयौ हरिरयमिति व्यक्तमेवा बभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यां येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाध्याय तुभ्यं चित्रं सकलमपि स प्रार्पयतोऽयपूर्वम् निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणन्तव्यातन्वाने मुमुचुरुषयः सामरा पुष्पवर्षम् दिव्यं रूपं तव च ततितं पश्यतां विश्वबाजामुच्चैर्मुच्चैरववृतवतीकृत्य विश्वाण्डभाण्डम् सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोत्सवो कुण्डीतो यैरसि च तपुनाद्यञ्जलं विश्वलोकान् हर्षात्कर्षात् सुभगुणनृते केचरैरुत्सवेऽस्मिन् बेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्ध युद्धाः देवोपेदैर्भवनतनुरैर्सङ्गदा भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरातेतपातालमापुः पाशैर्बन्धं पतकपतिना दैत्यमुच्चैरवादीस्तातीरीकन् दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्बं वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्नस्त्ववीत्वा दत्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैर्लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्
मत्सायुज्यं भज च पुनरीत्य मत्सायुज्यं भज च पुनरीत्यन् वगृह्णाबलिन्तं विप्रैसन्दानितमखवरः पाकिवातालयेश नारायणाखिल गुरु भगवन्नमस्ते। पुरा हयग्रीव महासुरेण षष्ठान्तरान्तोद्यतकाण्डकल्पे निद्रोन्मुख ब्रह्म मुखाधृतेषु वेदेष्वधिक्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुर्नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वद्मृद्युत् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वमदृश्यथा कश्चन बालमीनः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द क्षिप्तञ्जले त्वां चकितं विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपं वापीं शरश्चानशिषे विभो त्वम् योगप्रभावात् भवधाययैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्तेह निवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारे युत्कूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेश करीमवाप्तां नौरूपिणी मारुरुहुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वदम्बुधेराविरभूर्महीयान् झषाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वतुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चाप दिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधाधयग्रीवमभीतृतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः नारायणाखिल गुरो भगवन्नमस्ते। वैवस्वताख्यमनुपुत्र न भागजाता नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिराद्वृथः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समौ सुमनसा महतीं वितन्वन् पूजां द्विदेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च सनृपेण परार्तिशीलो मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदाद्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटे विततान कृत्यां च तामसि धरां भुवनं दहन्तीं मग्रेभिवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलंशलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वं ययै स च भवन्तमवन्वदैव
भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानमृषेषु ननु भक्तदासः ज्ञानन्तपश्च विनयान्वित पितमेव मान्यं याह्यम्बरीश पदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदश्रमसावनंषीत् चक्रे गते मुनिरदधकिलाशीर्षोऽस्मै त्वद्भक्तमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमां नाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वापि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप स च मां पवनेश पायाः नारायण अखिल गुरो भगवन्नमस्ते। निर्वाणैरथ्यमानो दशमुखनिधनं कोसलेष्विष्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्र्यम् तद्भुक्त्या तत्पुरन्द्रीष्ववितसृषु समं जातगर्भासु जातः रामस्त्वल्लक्ष्मणेन स्वयमत भरतेनावि शत्रुघ्ननाम्ना सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द कोदण्डी कौशिकस्य क्रतुवरमविदुल्लक्ष्मणेनानुयातः यादो भूस्तादवाचा मुनिकथितमनुद्वन्द्वशान्तात्वकेतः नृणां त्राणाय बाणैर्मुनिवचनबलात्ताडगां पाडयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् मारीचन्द्रावयित्वां मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पदरजसा प्राप्य वैदेहगेहम् बिन्दानश्चान्द्रचूडन् धनुरवनिसुधामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समं भ्रातृवीर्यैः सदारैः आरुन्धानेरुषान्दे भृगुकुलतिलके सङ्क्रमय्यस्त्वतेजः यादे यादोऽस्य योध्यां सुगमिह निवसन् कान्दया कान्दमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्यादिवासं तादारब्धोऽभिषेकस्तव किल विहतः केगयाधीशपुत्र्या तादोक्त्या यादुकामो वनमनुजवधू संयुधश्चाबधारः पौराणारुध्य मार्गे गुहनिलयगतस्त्वं जडाजीरधारी नावासन्दीर्य गङ्गामतिपदवि पुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतो गतिसुगमवसश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रात्तिखिन्नन् खलु भरतमुखात् स्वर्गयादं स्वतातं तप्तो दत्त्वाम्बुतस्मै निदधित भरते पादुकां मेदिनीं च अत्रिं नत्वादगत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विरादौ सुगतिमकलयश्चारुभो शारभङ्गीम् नत्वागस्त्यं समस्ता शरनिगरसत्पत्राकृतिं तापसेभ्यः प्रत्यश्रौषि प्रियैषी तदनुजमुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चाभिदत्ते पदि पितृसुहृदं वीक्ष्य भूयो जडायुं मोदात् गोदातडान्दे परिरमसि पुरा पञ्चवड्यां वधूट्या प्राप्ताया शूर्पणख्या मदनचलधृते रक्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम् दृष्ट्वैनामृष्टचित्तं करमभिवदितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिगान् तक्षणा दक्षदोष्मा सौदर्या प्रोक्तवार्ता विवचद च मुगादिष्टमारीचमाया सारङ्ग्यः सारसाक्ष्या स्फुटितमनुगतः प्रावधीर्बाणघातम्
तन्मायाक्रन्दनिर्याविदभवदनुजां रावणस्तामहर्षि तेनार्तो वित्वमन्धः किमपि मुदमदास्त्वद्वदो पायलाभात् भूयस्तन्निं विजिन्वन्न हृददशमुखस्त्वद्वधूं मद्वदेनेदित्युक्त्वा यादे जडायौ दिवमथ सुहृदः प्रातनुः प्रेतकार्यम् गण्वानन्तं कबन्धं च खनितशबरीं प्रेक्ष्य पम्पातडे त्वं सम्प्राप्तो वातसूनं वृषमुदितमना प्रापाहि वातालयेश नारायण अखिल गुरो भगवन् नमस्ते। नीतस्ग्रीवमैत्रीं तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथयुगपत्पत्रिणास्तसालान् हत्वा सुग्रीवघातोद्यतमतुलबलं बालिनौ व्याजवृत्त्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणा यावनं राम सन्देशञ्चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदरुजव सम्पाति वाक्य प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्कान् झटिति स हनुमान् मौलिरत्नन्ददौ ते त्वं सुग्रीवाङ्गदादि प्रबलकपि च मूचक्रविक्रान्त भूमि चक्रोऽभिक्रम्य पारे जलधि निशिचरेन्द्रानुजा श्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोषत् प्रास्ताग्नियास्त्रतेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्य यातून्यामर्द्य दंष्ट्रा नखशिखरिशिलाशालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्ति प्रहरति गलदसुर्वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृति श्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचन हृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिल चमू भक्षिणं व्यक्षिणोस्त्वम् गृह्णन् जम्भारि सम्प्रेषितरथ कवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवित समरमृतैरक्षतैरक्षसङ्घैर्लङ्का भर्त्रा च साकन् निज नगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरंसीर्मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशचरं प्रार्दयः शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीता सुतौ ते वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्त खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु तत्
क्वनु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् जानकी कांत स्मरण जय जय राम राम आंजनेय स्वामी की जय नारायण अखिल गुरो भगवन् नमस्ते। Lalita ji, can you unmute? अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्तामिधो जातः शिष्यनिबन्धतन्द्रितमनः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हे हयमहीपालेन तस्मै वरानष्टैश्वर्य मुखान् प्रदाय दतिथस्वेनैव चान्ते वदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतम् ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरधाः सम्मदम्। बोलिए श्री परशुराम भगवान की जय। लब्धां नाय गणश्चतुर्दशवया गन्धर्वराजे मनागासक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसौदरे सममिमां चित्वाथ शान्तात् पितुस्तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरा पित्रा मातृमुदे स्तवाऋतवियद्धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिम् लब्ध्वा तत्परशुन्तदुक्तदनुजच्छेदी महास्त्रादिकम् प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्त सम्पत्गणैस्त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन् मुनिप्राणक्षेप सरोषगोहत च मूचक्रेण वत्सोरुतः शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् बिभ्रद्ध्यात महोदरोपनिहितं चापं कुठारं शरान् आरूढः सहवाहयन्त्रुकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुथाः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्र निवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्कुठारबाणविदलन्निःशेष सैन्योत्करो भीतिप्रद्रुत नष्टशिष्टतनयास्त्वामापतद्धेहयः लीलावारित नर्मदा जलवलल्लङ्केश गर्वापः श्रीमद्बाहु सहस्रमुक्त बहुशस्त्रास्त्रं निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरित्वां मुदा ध्यायन्तञ्चित सर्वदोषमवधि सोगात् परन्ते पदम् भूयोमर्षित हे हयात्मजगणैस्ताते हते रेणुकामाज्ञानां हृदयन्निरीक्ष बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन्
क्षत्रियां मेदिनीम् तातोज्जीवनकृन्नुपालककुलं त्रिसप्तकृत्वोजयन् सन्तप्यार्थ समन्त पञ्चकमहारक्तहृदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुनिः निश्यतीति शमितो युद्धात् कुमारैर्भवान् न स्यास्त्राणि महेन्द्र भूभृति तपस्तन्वन् पुनर्मज्जिताम् गोकर्णावधि सागरेण धरणीं दृष्ट्वार्धितस्तापसैः ध्यातेष्वासधृतानलास्त्रचकितन् सिन्धुस्रवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम् सदा सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द सान्द्रानन्दतनोहरे ननु पुरा दैवासुरे सङ्गरे कृत्ता अपि कर्मशेषवशतो ये तेन याता गतिम् तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दितां भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरि भारमथितां पोपाथो निधौ पातु कामेतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तौ हरे ऊचे चाम्बुज भूरम्मा मूनयिसुरा सत्यं धरित्र्या वचो नन्वस्या भवतां च रक्षण विधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयो वारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकन्तवाकेतनम् ते मुग्धानिलशालिदुग्धजलधे स्थिरङ्गता सङ्गताः यावत् तत्पदचिन्तनैकमनसस्तावत् सपाथो जभू त्वद्वाचौ हृदये निशम्य सकलानानन्दयन्नोचिवानाख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम् जाने दीनदशामहं दिविशदां भूमेश भीमै नृपैस्तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मनां देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापिता स्वान्तेष्वीशगतेषु तावक कृपा पीयूष तृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योत्तरे धन्यान् देवक नन्दना मुदहवः द्राजा सशूरात्मजः उद्वाहावसितौ तदीय सहजः कंसोऽथ सम्मानयान्नेतौ सूततया गतः पथिदथे व्योमोत्थया त्वद्गिराम् अस्यास्त्वामति दुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिगतान् तन्वीं कृपाणि मधात् गृह्णानश्चिकुरेषु ताङ्खलमति शौरेश्चिरौ सान्त्वनैर्नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथयातो गृहान् आद्यन्त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुण दुष्टा हि धीरे कदा तावत्तन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयन्नन्वसुरासुराश्च यदवो जानासि किन्न प्रभो मायावी स हरिर्भवद्वधकृते भाविसुरप्रार्थनादित्या कर्ण्या
यदूनदूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भता महिपतौ प्रेरणान्माययाम् नीते माधव रोहिणी त्वमपि भोः सच्चित् सुखैकात्मकः देवक्त्या जठरौ विवेशिथ विभो संस्तूयमानसुरैः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे नारायण अखिल गुरो भगवन्नमस्ते आनंद रूप भगवन्नैतेवतारे प्राप्ते प्रदीप्त भवदङ्घ्रिनिरीयमाणैः कान्तिव्रजैरिव घनाघनमण्डलैभ्याम् आवन्नृतिभिरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतोयैः आशासिताप्तिविवशेषु सज्जनेषु नैषा करोदयविधौ निशि मध्यमायाम् क्लेशापहस्त्रिजगतान् त्वमिह विरासीः बाल्यास्पृशापि वपुषा दधुषा विभूतिः उद्यत्किरीटकटकाङ्गदा हारभासा शङ्खारिवारि जगदा परिभासितेन मेघासितेन परिलेसितसूतिगेहे वक्षस्थली सुखनिलीन विलासि लक्ष्मी मन्दाक्ष लक्षित कटाक्ष विमोक्ष भेदैः तन्मन्दिरस्य खलकंस कृतामलक्ष्मीम् उन्मार्जयन्निव विरेजित वासुदेव शौरिस्तुधीर मुनिमण्डल चेतसोऽपि दूरस्थितं वपुर्वीक्ष्य निजेक्षणाभ्याम् आनन्द बाष्पपुलकोद्गमगद्गदाद्रः तुष्टावदृष्टिमकरन्दरसम्भवन्तम् देव प्रसीद परपूरुष तापवल्ली निर्लूनदात्र समनेत्र कलाविलासीम् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादि तेन मुदितेन चिरन्नुतो भूः मात्रा च नेत्र सलिला सृतगात्रवल्या स्तोत्रैरभिष्टुत गुणः करुणालयस्त्वम् प्राचीन जन्मयुगलं प्रतिबोध्यताभ्याम् मातुर्गिरा दधितमानुष बालवेषम् त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यात्या समारचयितुं स हि शूरसूनुः त्वं हस्तयोरधृतचित्तविधार्यमार्यै रम्भोरुहस्थकलहंस किशोररम्यम् जाता तदा पशुपसद्मनि योगनिद्रा निद्रा विमुद्रितमथाकृतपौरलोकम् त्वत्प्रेरणात् किमिव चित्रमचेतनैर्यद्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढम् शेषेण भूरि फणवारितवारिणाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वान्धारयन् स खलु धन्यतमः प्रथस्थे सोऽयं स्वमीश मम नाशय रोगवेगान् नारायण अखिल गुरो भगवन्नमस्ते भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोच्चलजलभरां कलितात्मजाम् अहो सलिलसञ्चयस्य पुनरैन्द्रजालोदितः जलौघैव तत्क्षणात् प्रमदमेयता माययौ प्रसुप्तपशुपालिकान् अपावृतकवाटिकां पशुपवाटिकामाविशन् भवन्तमयमर्पयन् प्रसवतल्पके तत्पदात् वहन् कपटकन्यकां स्वपुरमागतो वेगतः ततस्वदनुजारवक्षपितनिद्रवेगद्रवद्धटोत्करनवेदित प्रसववातैर्वातिमान् त्वरितमपातत्
त्वरितमापतन् भोजराट् अतुष्ट इव दृष्टवान् भगिनिकाकरे कन्यकाम् ध्रुवन् कपटशालिनो मधुहरस्य माया भवेद् साविति किशोरिका भगनिकाकरालिङ्गिताम् द्विपो नलिनिकान्तरादिव मृणालिकामाक्षिपन् अयं जामुफलपट्टके पिष्टवान् ततो भवदुपासको झटिति मृत्युपाशादिव प्रमुच्यतरसैव सा समधिरूढरूपान्तरा अध्यस्थलमजग्मुषी विकसदष्टबाहुस्फुरन् महायुद्धमहो गता किल विहाय सा दिद्युते नृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तक क्वचन चिन्त्यतान्ते हितम् इति त्वदनुजा विभो कलमुदीर्य तञ्जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराणेयुषी प्रगे पुनरगात्मजा वचनमीरिता भूभुजा प्रलम्ब भगपूतना प्रमुखदानवमानिनः भवन्निधनाय काम्यया जगति बभ्रमुर्निर्भयाः कुमारकविमारक किमिव दुष्करन्निष्कृपैः ततः पशुपमन्दिरे त्वयि मुकुन्दनन्दप्रियात् प्रसूतिशयने शये रुदति किञ्चिदञ्चत्पदे विबुध्य वनिता जनैस्तनय सम्भवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम् अहो खलु यशोदया नवकलाय चेतोहरम् भवन्तमलमान्तिके प्रथममापिबन्त्यादृशा पुनस्तनभरन्निजौ सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तोचिताः भवत्कुशलकाम्यया सकलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्नाददात् तथैव पशुपालक किमु न मङ्गलं ते निरे जगत्रितयमङ्गल त्वमहि पाहि मामया नारायण अखिल गुरु भगवन् नमस्ते तदनुनन्दममन्दशुभास्पदम् नृपपुरीं करदानकृते गतम् समवलोक्य जगाद भवत्पिता विदितकं ससहाय जनोद्यमः अयि सखे तव बालक जन्म मां सुखयतेऽद्य निजात्मज जन्मवत् इति भवत्पितृताम्रजनायके समधिरोप्य शशंसतमादरात् इह च सन्त्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभियादृतमाययौ अवसरे खलु तत्र च काचन व्रजपदे मधुराकृतिरङ्गना तरलषट्पदलालितकुन्तलाः कपटपोतकते निकटं गता सपदि सा हृतबालकचेतना निशिचरान्वयजा किल पूतना व्रजवधूष्विहकेयमिति क्षणं विमृशतीषु भवन्तमुपाददे ललितभावविलासहृतात्मभिः युवतिभिः प्रतिरोद्धुमपारिता स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने तमधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषित दुर्विषदूषितम् असुभिरेव समं थयति
त्वयि स्तनमसौ स्तनितोपमनिस्वना निरपतद्भयदायिनि जम्बपुः प्रतिगता प्रविसार्य भुजावुभौ भयदघोषण भीषण विग्रह श्रवण दर्शन मोहितवल्लभे वृजपदे तदुरस्फलखेलनम् ननु भवन्तमगृह्णत गोपिकाः भवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणः त्वमैवातनिकेतननाथ माम् अगदयन् कुरु तावकसेवकम् नारायण अखिल गुरो भगवन् नमस्ते। रजेश्वरः शौरिवशो निशम्य साम्रां व्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुन्निरीक्ष्य कञ्चित् प्रधार्तं शरणं गतस्त्वां निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपो भयविस्मयान्ताः त्वत्पादितं घोरपिशाचदेहं देहुर्विदूरेत्थ कुठारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् समुज्ज्वलन्नुच्चतरो हि धूमः शाङ्कामधादागरवः किमेषः किञ्चान्दनो गौल्गुल वोऽथ वेति मतङ्गसङ्गस्य फलन्न धूरे क्षणेन तावद्भवतामभिस्याद् युत्युल्लपन् वल्लवतल्लजेभ्यस्त्वं पूतनाप मातनुतास् सुगन्धिं चित्रं पिशास्यानहतः कुमारः चित्रं पुरैवाघतिशौरिणेदम् इति प्रशंसं किल गोपलोकः भवन्मुखालोकरसेन् माङ्क्षीत् दिने दिने दप्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यसदोद्व्रजोऽयं भवन्निवासा दयिवासुदेव प्रमोदसान्द्रपरितो विरेजे गृहेशिते कोमलरूपहासमितः कथा सङ्कुलितः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् अहो कुमारो मयि तत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणि त्वयीश किन्न कृतं वधूभिः भवत्वपुस्पर्शन कौतुकेन करात्करं गोपवधूजनेन नीतस्वमाताम्रसरोजमालाव्यालम्बिलोलम्ब तुलामलासीः निपाययन्ति स्तनमङ्गगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कथमान भेजे सा तादृशां पाहि हरे कथान् मां सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। कदापि जन्मक्षरदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुराः महानसस्त्वां सविधे निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालकप्रभीतिसङ्क्रन्दन सङ्कुलारवेः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुणचटच्चटारवः तदस्तदा कर्णन सम्भ्रमश्रं प्रकम्पि वक्षोजभराव्रजाङ्गनाः भवन्तमन्तर्द्रदृशुः समन्ततः विनिष्पतद्दारुणदारुमद्यगम् शिशोरहो किङ्किमभूदिधृतं प्रधाव्य नन्दनः पशुपाश्च भूसुराः
हवन्तमालोक्य यशोदया धृतम् समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयः विशङ्कटैयच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोदधार्थिनः प्रदोदने लोलपदाम्बुजाहतम् मया दृष्टमनो विपर्गयात् इतीश ते पालकबालका जगुः धिया तथा किञ्चित् जानतामिदं कुमारकाणामतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मनागिवाशङ्क्यत दृष्टपूतनैः प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमास्पृशुरङ्गनाजनाः अये सुतं देहि जगत्पतेः कृपातरङ्गपातात् परिपात मध्यमे इति स्म संगृह्य पिता त्वदङ्गकम् मुहुर्मुहुः शिश्लष्यति चातकण्टकः अनोनिलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवम् प्रपूजितस्तत्र ततो द्विजातिभिः विशेषतो लम्बिता मङ्गलाशिषः व्रजन्निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजान् जहीः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते त्वामेकदा गुरुमरुत्पुरनाथ ऊढुं गाढाधिरूढ गरिमा पारयन्ति माता निधाय शयने किमिदं पतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्का तावद्विदूरमुपकर्णित घोरघोषव्याजृम्बिपांसु पटलि परिपूरिताशः वात्यावपुः किल दैत्यवरस्तृणावर्ताख्यो जहार जनमान सहारिणन् त्वाम् उद्दामपांसुति विराहत दृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य वृषौरुरोद तावत् सदा न ववरोऽपि च दीनमूर्तिः भावत्कभार परिधारणलूनवेगः सङ्कोचमाप तदनुक्षत पांसु घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णन वशत् उपगम्य गेहम् कृन्दत्सु नन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्वखिल मुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलास्तदनु गोपगणा बहिष्ट प्राशानपृष्ठभुवि देहमतिस्थविष्टम् प्रैक्षन्त हन्त निपतन्त ममुष्य वक्षस् यक्षीणमेव च भवन्तमलौहसन्तम् ग्रावप्रपात परिपृष्ट गरिष्ठ देह भ्रष्टा सुदुष्ट धनुजोपरि दृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य गोपाधदुर्गिरिवरादिवनेन रत्नम्
एकैकमाशु परिगृह्य निकामनन्दन् नन्दादिगोपपरिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रतिपदं प्रणुमो भवन्तम् भूयोऽपि किन्नु कृणुमः प्रणतातिहारी गोविन्द एव परिपालयतात् सुतन्नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं धनुजमेव मयि प्रदुन्वन् वातोद्भवान् मम गदान् किमुनो दुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्तये त्वाम् नारायण अखिल गुरो भगवन् नमस्ते। गूढौ वसुदेवगिरा कर्तुन्ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिस्त्वत् गृहौ विभो गतवान् नन्दोतनन्दितात्मा बृन्दिष्टं मानय नन्दोतनन्दितात्मा बृन्दिष्टं मानयन् मुह्यमिनाम् It is Gudha Vasudeva Gira Kartunte Nishkrasya Sanskaran Hridgata पुरातत्वो गर्गमुनिस्त्वद्गृहो विभो गतवान् नन्दोतनन्दितात्मा बृन्दिष्टं मानयन् मुयमिनां मन्दस्मितार्धमूचे त्वत्संस्कारान् विधातुमुत्सुकदीः यदुवंशाचार्यत्वात् सुनिभृतमिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो अनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे तव नाम रहसि विभो कृषिधातुणकाराभ्यां सत्तानन्दात्मताङ्किलाभिलपत् जगदगकर्षित्वं वा कथयदृशि कृष्णनाम ते व्यतनोत् अन्यांशौ नाम भेदान् व्याकुर्वण्णग्रजे च रामादीन् अतिमानुषानुभावन्य गदत्वामप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकै पुनः शोकैः दुह्यति यः स तु नश्येदित्यवदत्ते महत्व ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदम् श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गन् तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेत्यनभिलपन्नित्यादित्वा मवर्णयत् स मुनिः गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो निर्गम्य श्रीमरुत्पुराधीश सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। Raji, can you unmute? Unmute Indraji. Sorry, I unmute. Okay. ऐ सबल मुरारे
पाणिजानोप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुकभाजौ चेरुतुश्चारुवेगात् मृदु मृदु विहसन्तौ उन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तौ व्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनॄणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादौ व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितौ वन्द्यमानौ द्रुतमथ जननी भ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदा सन्यदा धन्यधन्या कपटपशुपमध्ये मुग्धहासान् कुरन्ते दशनमुकलहृद्यौ वीक्ष्य वक्त्रञ्जहर्ष तदनुचरणचारी धारकैः साकमारात् निलयततिषु केलन् बालचापल्यशाली भवनसुखविलालान् वत्सकंश्चानुधावन् कथमपि हृतहासैर्गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृता पत्यभृत्याः मुरहरमुहुरत्यन् ताकुला नेत्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलन् क्वापि नृत्यन् सदय युवति लोकैर्र्पितं सर्पिरश्नन् क्वच नवविपक्वन् दुग्धमप्यापिबस्त्वं मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलाहाम् अग्रतो नैव कूर्वे इति विहितमतिखिन् देवसन्त्यज्य याज्ञां दधिघृतमहरस्त्वन् चारुणाचोरनेन तव दधिघृतमोषे घोषयो सा जनानाम् अभजत हृदि रोषः नावकाशन्न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वार्तगेनादिनाथ नारायण अखिल गुरु भगवन् नमस्ते। हरिदेव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्धये परिजृम्भणतो व्यपावृते मदने विश्वमचष्टवल्लवी पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्चये वञ्चन क्रुधा तव मृदभोजनमुचुर्भकाः ऐते प्रलयावधौ विभो क्षितितो याति समस्तभक्षिणः मृदुपासनतो रुजा भवे इति भीता जननी चुकोपसा अयि दुर्विनीयात्मकत्वया किं
सहस्रावत वत्सु भक्षिता इति मात्र गिरं चिरौंडिको वितथान्तुं प्रतिजग्मुषे हसन् ऐते सकलैर्विनिश्चिते विमतिश्चेदवदनो विदार्यताम् इति मातृविभर्सितो मुखं विकसत् पद्मनिभो व्यदारयः अपि मृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथ्वीं निखिलान्न केवलं भुवनान्यप्यखिलान्यदीदृशः कुचित् वनमम्बुधि क्वचिदभ्रङ्ग कुचित् रसातलम् मनुजादनुजः क्वचित् सुराः ददृशे तदा त्वदानने कलशाम्बुदिशायनं पुनः परवैकुण्ठपदाधिवासिनं स्वपुरश्च नित्यार्भकात्मकं कतिधात्वान्न ददर्श सामुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटवीक्षितो भवान् अनुवस्थान जगतां पतातनोत् धृततत्त्वधियन्तदा क्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् नारायण अखिल गुरो भगवन् नमस्ते। एकदा ददिविमातकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपटया निवारयन् अङ्कमेत्यपपिवान् भयोधरौ अर्धपीठकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिश्रुतन् धर्तुमाशु जननी जगामते सामीपीठरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमपगृह्य पातिटौ हन्तदेवदधिभाजनं त्वया उच्छलध्वनितमुच्छकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्शसा सद्य एव दधि विस्तृतं क्षितौ वेदमार्गपरिमार्गितं तौलशा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलूखले दीयमाननवनीतमोतवे त्वां प्रगृह्य बत भीतभावना भासुरानन सरोजमाशुसा रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे बन्धुमिच्छति यमेव सज्जनः तां भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहून् दूयनायुलो द्व्यङ्गुलो नमखिलं किलेक्ष्यता विस्मितोत्स्मितसखीजनिक्षितौ तां स्विन्नसन्नवपुषन्निरीक्ष्यतां नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपया निवन्याथथा स्थीयतां चिरमुलूखले खले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुगमो विभो भवान् सन्न्यतः किम सपाशयानया एवमादितिविजैरभिष्टुतः वातनाथ परिपाहि मां गदात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। मुदासुरोघैस्त्वमुदारसम्मतैरुदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखले लगन्न दूरतो द्वौ ककुभावुदैक्षथाः
कुबेरसूनुर्नलकूबराभितः परो मणिग्रीव इति प्रताङ्गतः महेशसेवाधिगतः श्रियोन्मदौ चिरङ्किल त्वद्विमुखावखेलताम् सुरापगायाङ्किलतो मदोत्कटौ सुरापगायाद् बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदे कप्रवणो निरैक्षत भिया प्रिया लोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमो भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तो ककुभात्मताञ्चिरं हरिन्निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहां गतो व्रजान्ते ककुभौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथाविधं समेयुषामन्थरगामिना त्वया तिरायितो लूखलरोधनिर्धुतौ चिराय जीर्णो परिपातितौ तरु अभाजिशाखि द्वितीयं यदा त्वया तदेव तद्गर्भतला निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्त्वैः इहान्य भक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतो वृणानौ खलु भक्तिमुत्तमाम् ततस्तरुद्दारणदारुणारवप्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतो भतार्भकः हरेः प्रभावात् परीक्षतो धुना महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् नारायण अखिल गुरो भगवन् नमस्ते भवत्प्रभावा विदुराहि गोपाः तरुप्रपातादिगमत्रकोष्ठे अहेतुमुत्पादगणं विशङ्क्य प्रयातुमन्यत्र मनोविदेनुः तत्रोपनन्दाभिधगोपवर्याः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यं विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तत् खलु नन्दमुख्या विधाय गोष्ठीनमथ क्षणेन तदन्वितत्वज्जननी निविष्ट गरिष्ठयानानुगता विचेलुः अनुमनोज्ञध्वनिधेनुपालीखुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रबीयनाज्ञायत मार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीशनन्दप्रसूनकुन्द प्रमुखत्रुमौघम् अमोदथाशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेष्वशेष गोपेषु सुखासितेषु वनश्रियङ्गोपकिशोरपाली विमिश्रितः पर्यगलोकथास्त्वम् अरालमार्गागत निर्मलापाम् मरालपूजात् कृत निर्मलापाम् निरन्दरस्मेर सरोज वक्त्राङ्गलिन्द कन्यां समलोकयस्त्वम् मयूरकेकाशतलोभनीयं मयूखमाला शबलं मणीनां विरिञ्च शृङ्गेर्गिरिञ्च गोवर्धनमैक्षतास्त्वम् समन्ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवती विवैकाः तथा विधेस्मिन् विपिने पशव्ये समुत्सुको वत्सगण प्रचारे चरन् रामोऽथ कुमारकैस्त्वं समीर गेहाधिप पाहि रोगात् नारायण अखिल गुरो भगवन् नमस्ते
सरलमधुकृद्वृन्दे वृन्दावनेऽथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधर सखो देवश्रीमन्विचेरिथ धारयन् गवलमुरलीवेत्रन्नेत्राभिरामतनुद्युतिः विहित जगति रक्षौ लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वौ वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुल यमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभस विलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपिथ क्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतन जवक्षुर्नक्षोणीरुह क्षतकानने दिवि परिमिलद्वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्योर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्ते बालैः सहेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयन्नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन्नग्निः प्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनोगणे किरति सुमनो वृन्दौ वृन्दावनात् गृहमय्यथा ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारातारूढमोदमुदीक्षितः जनित जननी नन्दानन्दः समीरणमन्दिर प्रथित वसते शौर्ये दूरे कुरुष्व ममामयान् सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ Krishna Arpanamastu. Awesome chanting, well prepared and finished quite in time only. So another 7, 8 minutes, but we can do still better. So in middle, we have gone little slower. So I will suggest this time we should make pairs, like 26, 27, 28, 29, 50 will pair back with 26.
and go through this recording, only your part, and check each other's, because some mistakes are not nice, like where to break that sandhi, and couple of them have made such things. So while giving the split and all, we have said, but I think some corrections are needed. And thank you for Padmaji, who has fitted in for Leelama. Suddenly she disappeared, and you have chanted her, I think 38. But the only thing, see, in your book, you should write where we have to chant what. So after Shloka 2, there is Narayana to be chanted 16 times. So that was not chanted. So we will not remember it. If it is written in our book, then if we are doing impromptu reading, when we will see that, it will come. So that's what I'm saying, right over there, because later we don't remember. So please Yes, do write. yes. And then once I post this on YouTube, y'all just see each other's and correct. Lot of corrections needed. Just pair 26 with 27, no? 28 and 29, 30, 31, 32, 33, each other's. So 31 will check like that. And then 50 will pair with 26 back. So 26 will have two people to see, 27 and 50. We'll do like that. And for 38, it will be back to Padmaji only. So somebody will have to correct her twice. So please do that. Help each other. We can improve this. Next week, I'm not sure whether we can accommodate 75th Dashakam, because it's quite big. We won't finish on Monday 3 Dashakams. On Monday, we will finish 73 and 74. So 75th we will keep for the next time something, and we'll do up till 74. So we can still do better. So far what has done is fantastic, and we had actually a great start from Shailaja. She did so awesome. That speed was perfect, the chanting was perfect. It was very clear, excellent it was. So if we can hold up to that kind of a speed, and our dashakam only, if we concentrate and practice little more. Some of you have not practiced so much. So our own dashakam, if we can do at a time when we are doing one dashakam. So for next week, if you are choosing your dashakam, just give your full heart to it. Go back to the class video, what has been done, read the meaning and come, where it was broken, how it was broken. I just remember number 6 shloka, but I don't know from which chapter and who chanted it. So it's going to be like it was Vakshasi was the break, and Akshinam. So it was then Vakshas, like that. The stop was done at Vakshas, and Yakshinam. Yakshinam is not a word. Akshinam is the word, and Vakshasi is the break. It is verse number 6 from some dashakam, which I am not remembering now. But I remember. So such kind of things are happening. So we can chip it at this itself. So we don't have to. So not a grave mistake or something, but when we are seeing that in class with such detailed meanings, or where to break, how to break if you're not able to. So that breaking we should know. So when you are next week, when you come with your dashakam, if you're not able to hold the breath, it's fine, but break it in a correct way. And if you're not able to go back to class recording and search in YouTube and all, just see S.N. Shastri's book, how he has given the meaning, because he has plucked out that word. Then you will get the break of that word over there also. So that could be one of the ways that we get. So all beautiful altars, as always, very nice and very peaceful, very nice. And everybody, there was no rush. Everybody held that bhav. And it was very nice, soothing, all altars to look so good, beautiful. So we'll continue this next Tuesday also. And then we'll get our both weeks from the following thing. And by the time we will reach that 90th Dashakam, it's going to be intense. And then keep planning and keep putting that sankalpa for Guruvayur. We have to be over there once we complete this. Those who are coming from far, we will take a poll, which time, what time. From far also people have to come. US, UK, Singapore, Malaysia. So we will see how. Okay, so we'll end today's session. Thank you. Thank you for joining next Tuesday with
still better version. This was better than last week. Next week it will get better than this. Thank you. Hari Om. Hari Om, Varsha ji. Hari Om, Hari Om. Hari Om. Hari Om. Thank you. Hari Om, Varsha ji. Hari Hari Om. Om. Hari Om, Om. Varsha ji. Thank you. Hari Om. Thank you. Hari Om, Varsha. Thank you so much. Thank you. Sumita ji, it's your Navratri altar. Yes. Beautiful. Just loved it. Very Thank you so nice. much. Beautiful. Nice Devi Darshan. Hari Om, everyone. Thank you. We'll leave for daily Hari Krishna. Om, Hari Om, Hari Om, Varsha ji.